अस्य श्री बृहस्पति कवचस्य स्तोत्रमन्त्रस्य ईश्वर ऋषिः अनुष्टुप् छन्दः गुरुर्देवता गम्बीजं श्रीं शक्तिः क्लीं कीलकं गुरुप्रीत्यर्थे पाठे विनियोगः। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम् अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरु कर्णौ सुरगुरुः पातु नेत्रे मे भृषदायकः जिह्वां पातु सुराचार्यो नासां मे वेदपारगः मुखं मे मातु सर्वज्ञो कंठं मे देवता गुरुः भुजङ्गागिरिशः पातु करौ पातु शुभप्रदः स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणः नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः कटिं पातु जगद्वन्द्य उरु मे पातु वाक्पतिः जानुजंगे सुराचार्यो पादौ विश्वात्मकस्तथा अन्यानि यानि चांगानि रक्षेन्मे सर्वतो गुरुः इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्।